ओके ओके। ग्रन्थमध्ये अन्तिमे अन्तिमे पृष्ठे भवति। जी जी अन्तिमे जी। हाँ प्रश्ने हाँ। अत्र अत्र किं द्रष्टव्यं? तत्र अस्य शुद्धिपत्रे जी अतितुर्यम् अपितुर्यम् अपि इति स्थाने अति इति श्लिष्टतरः प्रदीयते। जी जी। अच्छा, अत्र पृष्ठसङ्ख्या का अस्ति शुद्धिपत्रे? शुद्धिपत्रं पृष्ठसङ्ख्या भवता शुद्धिपत्रम् अवलोक्यते। यतोहि अर्थान्तरे यदि चतुर्दशाङ्गी इति पाठः चतुर्णां जागृदादीनां चतुर्णां भुजानां भुजाः अङ्गानि यस्याः एवं विधाः यदि विग्रहः पदसङ्गतिर्भवति तर्हि तस्य सर्वाङ्गे अपि तुर्या इति स्थाने अपि इति तस्य समन्वयः न भवति। अतितुर्या इति पाठः भवितव्यः। जी जी। हाँ हाँ जी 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 जी। दृष्टं दृष्टं। जी तत्र क्षमाङ्गी इति कृते सति अपि एका अपरा अपि वर्तते, तेन सङ्गतिः न लगति। यतोहि हृदये अलक्षा इति अकार ककारयोः शिवपरत्वं प्रतिपादितम् अस्ति। जी जी। जी सर। एक अंगी क्षमा यस्य बहु चुङ्कारः चूं करोति चूं करोति दिवाकर जी प्रार्थते यत् स्वकीयं मैक् इति पदवाच्यं विधीयताम्। यतोहि यदानीम् आवश्यकं स्यात् यदानीं वार्तालापः तदानीमेव आन् क्रियते। यद्वा भवताम् अस्य पार्श्वे कश्चित् इलेक्ट्रानिक् उपकरणं प्रतीयते। दूरे अस्ति। इदानीं नयाति। नायाति। अष्टाविंशततमे शताधिक-अष्टाविंशतितमे पृष्ठे जी प्रथमस्य ऊनविंशतितमः सूत्रं चैत्याति पशु पशु इव जडत्वरुजैकभावो जी ऊनविंशे कश्चित् पाठभेदः यद्वा संशोधनं तु नास्ति। क्षमातमाङ्गिनी जयति मध्यपदे पितुर्या मध्यपदे अतितुर्या तुर्यातीत अतीततुर्या अति अतिरेके अर्थे भवति अतीते वा अर्थे भवति। अतिगत अतिक्रांत अतिक्रांत अपि इति तु समुच्चयार्थं भवति। क्षमामाङ्गिनी ज इति मध्यपदे अपि तुर्या कस्य कश्चित् पाठभेदः संशोधनं वा स्यात्।
तया रीत्या अर्थः अन्वयः भविष्यति। एतस्यैव पदस्य सर्वोत्कृष्टतां मध्यपदे तुरीयापि एतस्यैव पदस्य अतीति शब्देन उन्मीलिता। अवलोक्यताम्। अपि इति पदेन नहीं, अतीति पदेन। पृष्ठसंख्या क्या भवति संस्कृते? अधिक क्षमातमाङ्गिनी जयति मध्यपदे वितुर्या। एतस्यैव पदस्य उत्कृष्टता भवति एक शताधिक अष्टाविंशतितमे स्तोत्रे पृष्ठे अस्य ऊनविंशतमे सूत्रे सर्वाङ्गे तो हि अपि इत्यनेन समुच्चये सति मुख्यत्वं दीयते। यदि समुच्चये अपि इति अनेन तुरीयातीतस्य एकस्तु मुख्यत्वं नाभिप्रीयते, अभिप्रेतं न भवति, अभिव्यक्तं न भवति। अतएव अतीततुर्ये अपि इति पकार इति स्थाने तकारः समीचीनः। अतीततुर्या तुर्यातितुर्यघटितानहृतप्रदेशाम् ईश्वरीं परशिवस्य परामृशाम् तुर्यं द्विखण्डमभवस्य जगन्यभागो मूढातितुर्यमनयोरनुभूषमत्तम्। प्राप्तं तत्र तकारः पकारस्थाने तकारः अस्ति न वा? आत्माङ्गिनी जयति मध्यपदेऽपि तुर्यापि पि इति वर्तते। अपि अतीति तुर्या, ति इति कर्तव्यः। अतितुर्या अतितुर्या। जी। अनेन प्राक्तने यत् तुर्यातीतत्वं तुर्यातीतत्वम् अपि भवति और चतुर्दशाङ्गानाम् अत्र विसङ्गतिः आयाति। एवं स्यात् एवं चतुर्भुजौ अपि विभाव्य चतुर्भुज विभाव्य चतुर्दशाङ्गा इति पंचदशाङ्गा पंचदशाङ्गा पंचदशा जागृत स्वप्न सुषुप्ति तुरीयातीता अंगानि अस्याः सा एवं भवति। तर्हि मया केवलं मूलश्लोकदृशा अस्य अन्वयः कृतम्। जी जी। तत्र वृत्ति इत्यनेन काचित् स्वपार्श्वात् स्वबुद्ध्यापि वहनीयम्। तत्र प्रातिभं ज्ञानं यदनेन प्रोक्तं शिवानन्दस्वामिनः जी जी। गुरोरनुग्रहेण परदेवतायाः उपासनादिभिः यत् प्रातिभं ज्ञानम् उत्पद्यते तस्यापि काचित् न्यूनता नास्ति। आरविष्यामः तावत् सर्वे ज्ञातः। जी जी जी। रामसलाई जी 5 वादने
तत्प्राक् तत्परम् आगमिष्यति। दिवाकर महाभागः सर्वं कुशलं वर्तते। कुशलं वर्तते स्वामी शरण। दिवाकरजी श्वः गन्तव्यम्। जी श्वः अत्र श्वः विद्यापीठे कार्ये विद्यापीठात् इदानीम् अवकाशः मिलिष्यति। विद्यापीठ वहाँ जाके पता लगेगा। परीक्षा का कार्य है कोई। अच्छा अच्छा। परीक्षा या कार्य वशेन तो प्रातः गत्वा कार्यं कृत्वा आगमिष्यामः दिवाकरजी। सायंकाले सायङ्काले इतः गन्तव्यम्। अपराह्ने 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 अत्र अपराह्ने प्रयत्नं करिष्यामि। प्रयत्नं पूर्णरूपेण करिष्यामि। सुप्ति ॐ पञ्चाशद्वर्णभेदैर्वेदवदनदोः पादयोः कुक्षिवक्षो देशां भास्वत्कपरदा कलितशशिकलानन्दवृन्दावदाताम् अक्षस्रकुण्ठचिन्ता लिखितवरकरां लेखनान्तसंस्थां अच्छाकल्पां भारतीं तां नमामि। स्तुमस्त्वां वाचमव्यक्तां हिमकुन्देन्दुरुचिषां कदम्बमालां बिभ्राणामापादतललम्बिनीं ये त्वां पाण्डुरपुण्डरीकपटलस्पष्टा विरामप्रभां सिञ्चन्तीमवृतप्लवैर्दिवशो ध्यायन्ति मूर्ध्नि स्थिताम् अश्रान्तं विकटस्फुटाक्षरपदा निर्याति वक्त्रहम्बुजात् तेषां भारति भारती सुरसरित्कल्लोललोलमिवत्। इदानीं अस्माभिः कति द्वाविंशः इदानीं मधीयते। जी सुप्तिप्रभृत्युदितचैत्यविजृम्भितस्य सुप्तिप्रभृत् चतुर्विंशतिसूत्रम्। चतुर्विंशतितमं सूत्रं अध्येयम्। चन्द्राग्निभूः इदानीं सर्वादवत् मातृकाक्षराणां भगवत्याः बाहुषु अंगेषु तदनन्तरं श्रीचक्रे तदनन्तरं खण्डत्रये वाक्प्रमे इत्यादौ श्रीचक्रे तदनन्तरम् इदानीं वर्णस्य विद्यायाम् एतेषां कलासु पञ्चदशनित्यासु समन्वयः कथं क्रियते तदस्मिन् श्लोके आयाति। चन्द्राग्निभुक्षिभुगग्निरथः समस्वम् चन्द्राग्निभुक्षसि भुगग्निरथः समस्वम् भानुः पदे पदयुतं त्रितयं स्वरादौ भानुः पदे पद इदं त्रितयं स्वरादौ खण्डत्रयात्मकमखण्डपदं च तद्वत् खण्डत्रयात्मकमखण्डपदं च तद्वत् तद्विश्रमः प्रतिदशं समसङ्ख्यतैषाम् तद्विश्रमः प्रतिदशं समसङ्ख्यतैषाम्। अत्र पुनः पुनरावर्तमानाभिर्दशाभिरेव तिथिभिः कालो व्यवस्थाप्यते। अवनोपनिषद् रीत्या पञ्चदशनित्याः कालस्य परिणामावलोकिनी स्थितिः पञ्चदशनित्याः भवन्ति। कालः यः परिवर्तते पुनः अमावा आगच्छति अनन्तरं पुनः भवति तिथीनां विकासः भवति तत्सर्वम् अस्य परिणामावलोकनम् अस्य परिणामः यथा अवलोक्यते यथा केन हेतुकया प्रेरिताः कलाः परिवर्त्यन्ते तस्य ऊहा। अतः पुनः पुनरावर्तमानाभिर्दशाभिरेव तिथिभिः को व्यवस्थाप्यते। तिथयश्च शुक्लपक्षे 15 कृष्णपक्षे च तावत्या भूय 30 संख्याताः पुनः पुनरावर्तन्ते। अत्र येषां मते 30 संख्या इति प्राचीनासु विद्यापद्धतिषु एकैकस्य कृष्णपक्षस्य पृथक् गण्यन्ते भगवन्।
जी पक्षस्य तिथयः 15 एक जी पृथक् भवन्ति। यथा तैत्तिरीयारण्ये सर्वेषां कृष्णपक्षस्य पूर्यमाणस्य पक्षस्य अपूर्यमाणस्य पक्षस्य जी तीनाम् अविधानानि भिन्नं सन्ति। प्रचलिता जी तायेश्वर्यादि नित्यान्ताः तिथयः व्युत्क्रमेण विपरीतक्रमे ते कृष्णपक्षे कृष्णपक्षसम्बन्धिन्याः मन्यन्ते। किन्तु जी प्राचीनासु पद्धतिषु कृष्णपक्षतिथयः पृथक् नामधेयाः सन्ति। एवम् आहत्य कति भवन्ति? 30 कलाः 30 संख्याका पुनः पुनरावर्तन्ते। नो चेत् 15 एव आवर्तनं स्यात्। प्रतिपत्तारभ्य राकान्तं राकामारभ्य प्रतिपत्तारभ्य एतेषां 15 कलानाम् एव कथं क्रमेण व्युत्क्रमेण च एतेषामेव आवर्तनं स्यात्। अत्र 30 संख्याकाः 30 संख्याकाः तिथयः भवन्ति इति अत्र वैदिकं मतम् एतत्, प्राचीनं वैदिकं मतम्। बहुधा आरण्यकादौ अधीतं भविष्यति, अत्र अधीतं स्यात्। लक्ष्मीधराचार्यैः लक्ष्मीधरी टीकायां प्रणीताः सन्ति तेषां तासां नामानि। अच्छा, कृष्णपक्षस्य पृथक् चतुर्भिः नामानि सन्ति, तानि जी जी उद्धृतानि। जी जी उद्धृतानि। अच्छा, राका कुहु सिरिवाली इत्यादि। प्राचीन एतत् प्राचीनं मतम्। ये उभयम् उभयं निर्दिष्टमस्ति। अत्र तत्र राकाकु तैत्तिरीय ब्राह्मणाधारेण धारेण आपूर्यमाणस्य पक्षस्य जी जी अन्यपक्षस्य जी एवं विधानानि पृथक् पृथक् सन्ति इत्येव। त्रेधा सन्ति, त्रिविधं मतं वर्तते। एकस्तु शुक्लपक्षस्य विधानानि कामेश्वरी भगवानिन्यति भिन्ना इत्यादिकं। द्वितीयः कृष्णपक्षस्य उत्तरामारभ्य पर्यन्तम् एकं। द्वितीयं मतं वर्तते यत् 15 नित्यानाम् एकस्मिन्नेव अन्तर्भावः, कामेश्वर्याम् अन्तर्भावः। जी सर्वापि कलाः कामेश्वर्यां निवसन्ति कृष्णपक्षे, ततश्च शुक्लपक्षे सम्प्राप्ते ततः निर्गच्छन्ति। जी और तृतीयः पक्षः भवति, एकैकस्य कृष्णपक्षस्य विधानानि सन्ति और अमावास्याम् आरभ्य कृष्णपक्षस्य कृष्ण प्रतिपदम् आरभ्य अमावास्यापर्यन्तं पृथक् पृथक् अविधानानि भवन्ति। तो मातृकाचक्रविवेकः सम्भवतया अस्यैव भवति। तेषां क्रमः मम पार्श्वे वर्तते। एक यतिदण्डैश्वरी विधानम् इति नामधेयः ग्रन्थः वर्तते। आचार्य आदिशङ्कराचार्यस्य मन्यते। तस्य परिशिष्टे पूजापद्धत्यां तया रीत्या 30 कलानां 30 नित्याकलानां विधानानि सन्ति। तो यदि अस्माभिः तया रीत्या क्रियते केवलं तस्य ज्ञानमात्रं जी दृष्टौ दशानाम् तिथिरूपतायाम् इति समान दशानामेव तिथिरूपतायां तिथि समान तथा दशानां साम्प्रदायिकोपदेशः इति प्रमेयपदम् उपदिशति। दशानामेव तिथिरूपताम् अत्र 16 नित्यानां चतुर्णां चतुर्गुणितानां 16 संख्याः भवन्ति। 16 संख्या अत्र किञ्चित् प्रदर्श्यते अत्र यत् लिखितं विचरणा लिखितं तत्र सम्प्रदायिकोपदेशकः अर्थात् अत्र जी शिवानेन अपरः सम्प्रदायः। जी अत्र एकवारं पश्यन्ति। जी सार् पठ्यताम्। अस्यार्थः दर्शाद्या पौर्णिमान्ताः अन्ताश्च तिथयः दर्शनाम् अमावास्यानन्तरभाविनी प्रतिपत्कला ईषद्दर्शना दर्श आद्यायस्यान्ता दर्शा दृष्टा दृशता विश्वरूपा सुदर्शना आप्यायमाना आप्याया सुन्दृता इरा अपूर्यमाणा पूरयन्ती पूर्णा पौर्णमासी। एतानि नामधेयानि श्रुतिबोधितानि। लक्ष्मीधर्याम् अस्ति। जी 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 अच्छा, और अस्य शुक्लपक्षस्य एतत् शुक्लपक्षस्य जातं।
एत एव प्रायः एवं भवन्ति इति, अथवा आरण्यके जी प्रीति पीति पीति प्रपा हाँ हाँ जी जी एवं जी विधानि एवं विधानि अविधानानि सन्ति शुक्लपक्ष पूर्यमाणा अपूर्यमाणा। हाँ, अत्र आगतं प्रस्तुतं विष्णुतं संस्तुतं कल्याणं विश्वरूपं शुक्रम् अमृतं तेजस्वी तेजस्समिद्धम् अरुणं भानुमत् मरीचिमत् अभि अभितपत् तपस्वत् इति कृष्णपक्षदिवसनामानि। दिवसानां नित्याः सन्ति। संज्ञानं विज्ञानं प्रज्ञानम् इत्यादि शुक्लपक्षदिवसनामानि। तर्हि एव अत्र प्रोक्तं 30 जी अत्र 30 संख्याकाः पुनः पुनरावर्तन्ते। जी योगी दृष्टौ दशानाम् एव योगी दृष्टौ नाम योगिनः जी महार्थकार्येण महार्थमञ्जरीकार्येण एकम् अतीव ये बहुत रहस्यं जी गीतं योगी तत्पुरापि एकवारं प्रसङ्गः आगतः योगी कीदृशां मणिमालां कीदृशी मालां धारयति जी विमर्शसूत्रैकगुम्भितां योगी जी विमर्शसूत्रैकगुम्भितां जागृदादि अवस्थारूपी मणियुक्तां विमर्शसूत्रैकगुम्भितां जी मालां जी ही उद्वहति। योगी पंचदशात्मकः 15 गुणिकात्मकः कण्ठः भवति। इदानीं 12 कण्ठः भवति। कण्ठः इति योगिनः कण्ठे धारयन्ति। तत्र जागृदादि तुरीयान्तानाम् एकैकस्य चतुर्धा तस्य ऊहा कृते सति चतुर्मितं षोडशसंख्याकाः गुणिकाः भवन्ति। सा च गुणिका अवस्थारूपिण्यः गुणिकाः विमर्शसूत्रैक गुम्फिताः तत् योगी स्वकण्ठे धारयति। उद्वहति योगी उद्वहति। एवमेव अत्र योगिदृष्टौ दशानामेव तिथिरूपितां जागृतादिदशानां तिथिरूपतायां तिथिसमानसंख्यता दशानां साम्प्रदायिकोपदेशगम्य इति तदेव प्रमेयम् उपदिशति। दशानां सम्प्रदायः तेषां संख्या इत्यादि विधौ तेषां सम्प्रदायक्रम एव उपनि। यतो हि अत्र अस्माकं क्रमे यत् अस्माभिः क्रियते तत् परमहंसपरिव्राजकसन्न्यासोपनिषद् रीत्या क्रियते। जागृत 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 स्वप्न जागृत सुषुप्ति जागृत तुरीय। एवमेव स्वप्न जागृत स्वप्न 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 तुरीय स्वप्न सुषुप्ति स्वप्न तुरीय सुषुप्ति जागृत तुरीय स्वप्न तुरीय सुषुप्ति तुरीय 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 तुरीय। तो अत्र तुरीयातीत इति पंचदशसु अनुगताः षोडशसु अनुगताः अतैव पृथक् ऊह। एवं कृत्वा षोडश तत्र साम्प्रदायिकोपदेशगम्यः तदेव प्रमेयम् इति अग्रे पठ्यतां। चन्द्रोऽग्निभुक् इत्यादि चंद्रोऽग्निभुक् इत्यादि सूत्रद्वयेन दशायां तथा तथा रूपसंसारः पंचभूतात्मना एव कलापेन संपद्यते। तान्यपि भूतानि दशास्वभावान्येव। तथा हि जलतत्त्वात्मकः चन्द्रः सुषुप्तिरूपः, वायुतत्त्वात्मकः सूर्यः जागृतरूपः, तेजस्तत्त्वात्मकः वह्निः तेजस्तत्त्वात्मको वह्निस्वरूपः, पृथ्वीतत्त्वात्मिका प्रकृतिः गुणत्रयपर्याय तेजस्त्रयबीजभूता, तुर्यम् आकाशतत्त्वात्मकः पुमान् सकलप्रपञ्चबीजरूपिण्या प्रकृतेः विश्रान्तिस्थानं तुर्यातीतम्। यद्यपि सुप्त्यादौ कलानां बाहुल्यं विद्यते तथापि ताः कलाः पंचसु एव तत्त्वेषु अन्तर्भवन्ति इति प्रतिदशम्। इति प्रतिदशं पंचैव अंगदशाः। पंचमहाभूतानां और प्रकृति गुण पृथ्वी तेज वायु आकाशादीनाम् अग्नि सूर्य और चंद्र अपि वर्तते नहीं चंद्रः जलतत्त्वात्मकः जी जी चंद्रः एतेषां त्रिस्रीणां पंचमहाभूतानां तेषां च अन्वयेन
प्रकृतेः विश्रान्तिस्थानं तुरीयातीतं यद्यपि सुषुप्त्यादौ कलानां बाहुल्यं विद्यते यद्यपि सुषुप्त्यादौ कलानां बाहुल्यं विद्यते तथापि ताः कलाः पञ्चस्वेव तत्त्वेषु अन्तर्भवन्ति इति प्रतिदशं पञ्चैव अङ्गदशाः सुषुप्तिः जलं सुषुप्तिजाग्रत् वायुः सुषुप्तिस्वप्नः वह्निः सुषुप्तितुर्यं पृथिवी सुषुप्तितुर्यातीतम् आकाशः इत्येवं जाग्रदादावपि अङ्गदशापञ्चकविभागः अवगन्तव्यः। एवं प्रवृत्तिरूपासु सुषुप्तिजाग्रत्स्वप्नेषु प्रतिदशं पञ्चाङ्गदशागणनायां प्रवृत्तिरूपसंसारः पञ्चदश अङ्गवान् भवति। तान्येव अङ्गानि शुक्लपक्षस्य पञ्चदशतिथयः इति विवेकः। अथ निवृत्तिसंसारे प्रवृत्तिसंसारौ संसाराङ्गानां सर्वेषां निवृत्तिरूपता इति तत्र कृष्णपक्षस्य तिथयः पञ्चदश भवन्ति। प्रवृत्तिसंसारे वेद्यमयस्य चन्द्रस्य अभिवृद्धिः इति तत्संसारकस्य शुक्लपक्षता, निवृत्तिसंसारे वेद्यस्य चन्द्रस्य क्षयः इति कृष्णपक्षता तस्य इति विवेकः। सूत्रयोरक्षरार्थस्तु अग्निभुक् अग्निव्यापकः चन्द्रः, शशिभुक् चन्द्रव्यापकः अग्निः। एवं चन्द्रमा अग्न्योः स्वभावः अग्निः। न तु सर्वासु दशासु अग्निना चन्द्रकवलनं चन्द्रेण अग्निकवलनं विवक्षितं। तथापि प्रवृत्तिसुषुप्त्यादौ अग्निना चन्द्रकवलने शुक्लपक्षत्वहानिः इति अथ सम्मता। अनयोः चन्द्राग्नयोः समता भानुः स्वरवर्गादौ पदे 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 इदं तृतीयम्। भानुः चन्द्रस्य अग्निः इत्यनयोः समभावः सूर्यः भवति इति तावता अभिमृतं। नो चेत् प्रवृत्तिसुषुप्त्यादौ अग्निना चन्द्रकवलने शुक्लपक्षत्वहानिः स्यात्। तत्र यदि अग्निचन्द्रमसः समता इव भानुः इति ऊहे सति एव स्वरादौ स्वरवर्गादौ पदे पदे इदं तृतीयं संसारकलापत्वेन नियत अभिपेयम् इति शेषः। तद्वत् चन्द्रादिवत् खण्डत्रयात्मकं चन्द्राग्निभानुरूप खण्डत्रयात्मकं चन्द्राद्याकारेण विलसनम्। अखण्डपदं प्रवृत्तिपर्याय पृथ्वीरूपं चन्द्रादयः खलु गुणत्रयमयाः प्रवृत्तिपर्याय पृथ्वीविलासरूपाः इति विवेकः। अखण्डपदं गुणत्रयसमष्टिरूपत्वात् प्रकृतेः अखण्डपदत्वम्। एतच्च पदं चन्द्रादिपदवच्च संस्थानमिति एतद्वत् शब्दार्थः। तद्विश्रमश्च तस्य प्रकृतिरूपपदस्य विश्रान्तिस्थानम् आकाश स्वात्मतत्त्वम् इत्यर्थः। एतदपि पदं प्रतिदशं नियतम् इति अङ्गदशापञ्चक नैयत्यदशानाम् उक्तम्। येषाम् अङ्गानां दशासु नियतानां तिथिभिः समसङ्ख्यता वेदितव्या इति शेषः। भेदा विभेद समता तनुभिः सुषुप्तिः भेदा विभेद समता तनुभिः सुषुप्तिः प्रजागरपदे त्रिगुणीकृताभिः प्रजागरपदैस्त्रिगुणीकृताभिः दिव्यादिखं तिथिभिर्ननु शुक्लपक्षः पृथ्व्यादिखान्तरतिथिभिर्ननु शुक्लपक्षः कृष्णस्तु जागरपदादिगतन्निवृत्त्या कृष्णस्तु जागरपदादिगतन्निवृत्त्यः अतन्निवृत्त्या पदादिक तन्निवृत्त्या भेदा विभेद समता तनुभिः सुषुप्तिः सुषुप्तिदशा भेदस्य अविभेद इत्यनयोः समता भेदा नाम जागृत अविभेदः सुषुप्ति स्वप्नस्य उपलक्षणं समता तनु
सा सुषुप्ति स्वप्न और जागर और स्वतः सुषुप्ति त्रिश्रीणाम त्रिगुणीकृताभिः सा एव सुषुप्तिः पृथिव्यादिखान्ति खान्ततिथिभिः पृथ्वीमारभ्य आकाशपर्यन्तं यत् पंचदशतिथिषु यत् अन्वयः अस्माभिः चतुर्दशतमे सूत्रे अधीतं ताभिः तिथिभिः ननु शुक्लपक्षः शुक्लपक्षे एवं घटति एवं क्रमः भवति। कृष्णस्तु जागरपदाधिकतन्निवृत्त्या तस्य निवृत्तिर्भवति। अतः जागृतपदा सुषुप्तिम् आरभ्य जागृतवधिकं जागृतपर्यन्तं भवति कृष्णपक्षः। स्पष्टम्? जी। भेद इत्यादि भेदाभेदसमताः तनुभिः क्रमेण भेदाभेद तदुभय साम्यस्वरूपैः यस्य श्लोकसम्बन्धः भवति च वेदितव्यम् इति भेद इत्यादि विभेद समता तनुभिः क्रमेण भेदाभेद तदुभय साम्यस्वरूपैः सुषुप्तिः स्वप्न जागरपदैः त्रिगुणीकृताभिः पृथिव्यादिखान्ततिथिभिः पृथिव्याद्याकाशान्तांग दशारूपाभिः पंचभिस्तिथिभिः त्रिधा गणनायां पंचदशाभिः पक्षः भवति। एतावता द्विभिः प्राक्तनेषु श्लोकेषु सूत्रेषु यत् मीमांसितं तस्य संक्षेपः एव पक्षः। जागृतपदाधिक तन्निवृत्त्या सुषुप्तिम् आरभ्य जागृतपर्यन्तं भवति पंचदशतिथयः सुषुप्तिं जागृतदशाम् आरभ्य और तस्य तन्निवृत्त्याः तस्य सुषुप्तिपर्यन्तं भवति। एवं जागरपदाधिकता निवृत्त्याः तन्निवृत्त्याः शुक्लदशायां जागृतादि प्रथमम् जागृतादि प्रथमम् अन्त्यात् तु निवृत्तिः आसां तिथीनाम् अस्य अग्रिमः अपि पठ्यते तेन तुरीयस्य अपि अन्वयः आगमिष्यति। देहात्मिका पराभिमर्शा देहात्मिका पराभिमर्शा दैवा प्रवृत्तिविनिवृत्त्युभयादिभूता सैव प्रवृत्तिविनिवृत्त्युभयादिभूता वागर्धमिश्र वपुरिन्द्वनलार्यमत्र अनलार्थम् वागर्थमिश्रवपुरिन्द्वनलार्यमत्र त्रिपुटिका नवमूर्तिरेका त्रिपुटिका नवमूर्तिरेका। एतावता अत्र पंचदशतिथीनां तिथीन् निष्पाद्य तेषां शुक्लपक्ष कृष्णपक्ष इत्यनयोः त्रिगुणात्मिका त्रिखंडात्मिका और एकैकस्य त्रिगुणात्मिका त्रिगुणेभ्यः पृथिव्यादीनां अन्वयः कृते सति पंचदशनित्याः कृष्णपक्षस्य शुक्लपक्षस्य निष्पादिताः। तदनन्तरं पंचदशनित्यानां चक्रेण ये षड्विदैक्यम् एवं विध एव भवति। षड्विदैक्यं यत् त्रिविधम् ऐक्यं मंत्र चक्र आत्मा देवता गुरुः पश्चात् किं भवति कुंडलिनी गुरुः कुंडलिनी आत्मनः एतेषां मंत्रयोः मंत्रयंत्र गुरुः कुंडलिनी और किं तत् षोडा षड्विधम् ऐक्यं भवति प्रकारान्तरे षड्विधम् ऐक्यं भवति और क्वचित् प्रस्थानभेदेन त्रिविधम् ऐक्यं भवति। तिथीनाम् अर्थात् मंत्रात्मकानां तिथीनां चक्रेण अन्वयः श्रीचक्रेण वृत्तिं पठ्यतां भेदादित्येन भेद इत्यादि जी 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 जी। इदानीं महाप्रकृतिरूप
परात्मिकायाः विमर्शशक्तेः दशाविशेषरूपाणाम् अङ्गानां नवसङ्ख्याकत्वेन तस्याः प्रतिबिम्बरूपं श्रीचक्रमपि नवचक्रसमयरूपमिति वित्पादयन् एकवारं पुनः पठ्यताम्। जी भेद भेद समता तनुभि क्रमेण। अच्छा, तत् ज्ञातमासीत्। भेदे इत्यादि भेद अविभेद समतातनुभिः क्रमेण भेदाभेद तदुभय साम्यस्वरूपै। जी अथ तुर्यदशायां जागृदादि अथ प्रथमं तुर्यदशायां जाग्रदादि प्रथमम् अन्त्यात्तु निवृत्तिरासां तिथि निवृत्तिः आसां तिथीनां निवृत्त्या निवृत्तिरूप अङ्गीकारेण कृष्णपक्षः सुशब्दः भेदे एवं सिद्धसम्प्रदायिक कालविवेकयोगे दृप्तदृष्टेः पुरुषस्य कालपञ्चकत्वं सिद्ध्यति इति एतत् प्रमेयोपदेशः। सिद्धसाम्प्रदायिककालविवेकयोगे दृप्तदृष्टेः पुरुषस्य सिद्ध सांप्रदायिक काल विवेक योगः अयमेव दृप्तदृष्टेः पुरुषस्य यस्य पूर्णाहन्ता इति दर्प इति पूर्णाहन्ताया उपलक्षणं दृप्तदृष्टेः पुरुषस्य कालपञ्चकत्वं सिद्ध्यति इति एतत् प्रमेयोपदेशः। इदानीं महाप्रकृतिरूप परात्मिकायाः विमर्शशक्तेः दशाविशेषरूपाणाम् अङ्गानां नवसङ्ख्याकत्वेन तस्याः प्रतिबिम्बरूपं श्रीचक्रमपि नवचक्रसमयरूपमिति उत्पादयन् देहात्मिका इत्यादि। देहात्मिका देहरूपिणी अनेन त्रिपुरेश्वर्याः शरीरत्रयमेव मुख्यं रूपमिति वित्पादितम्। प्रकृतिरेव परावाग्रूपिणी स्वरसग्रहणलक्षणा एवं प्रकृतिरिति परावागिति व्यवधिष्ठा विमर्शशक्तिः। अत्र प्रकृति इति पदेन खट्त्रिंशत् तत्त्वात्मा अन्तर्वर्ती प्रकृति इति नाभिप्रेतुं। जी जी प्रकृतेः अस्य यौगिकः कश्चित् अर्थः प्रकृतिरेव परावाक्। तत्र प्रकृतितत्त्वम् अत्र नाभिप्रेतम्। जी परावाक् प्रकृतितत्त्वं प्रथमे खण्डे आगच्छति। प्रथमः खण्डः तु वैखर्यात्मकः। व्यवधिष्ठा विमर्शशक्तिः शिवप्रवृत्तिनिवृत्तिभयादिभूताः प्रवृत्तिसंसारस्य विषयसंसारस्य च प्रवृत्तिसंसारस्य निवृत्तिसंसारस्य विषयसंसारस्य च कारणभूतः सर्वोऽपि संसारः प्रकृतिमूलः प्रकृतिरेव विलासरूपत्वादित्यर्थः। वागर्थमिश्रवपुः न तु केवलं परावाग्रूपत्वात् शब्दरूपा अपि तु अर्थरूपा च मिश्ररूपा च सर्वव्यापी वस्तुनः शब्दमूलत्वात् शब्दे अंतर्भाव एवं रूपता त्रिपुरेश्वरी। रामसरा जी पढ़ेंगे। इंदो अनलर्यमादि त्रयी एकैक युक त्रिपुटिका प्रमेय प्रमाण प्रमात्र समुदाय लक्षणा इंदु अनलार्यमणां त्रय्या एकैक युक एकैकं प्रत्येकं युज्यते इति एकैक युक एवं प्रत्येकं प्रवृत्तिरूपेण चंद्रेण निवृत्तिरूपेण अनलेन रूपेण अर्यमणा सूर्येण युक्ता या त्रिपुटी प्रमेयादि पुरत्रयी तत्स्वरूपा सती तत्त्वतः एकरूपापि विश्रान्तिदशायाम् अद्वितीयाम् अपि द्वितीयापि नवमूर्तिः नवसंख्याक स्वरूप भेदः। नवसंख्या इत्यनेन नवावरणत्वं चित्रिकायां नवारणं चिदगगनचन्द्रिकायाम् आगच्छति। तत् नवारणं मन्त्रम् एकैकक्ष कदाचित् यथा एकारः ईकाररूपिणी ककाररूपिणी लकाररूपिणी यदि येषां पुनरावृत्तानां पञ्चदशी मन्त्रे पुनरावृत्तानां एकं कृत्वा यथा ककारः कतिवारं त्रिवारम् आगच्छति। ककारः त्रिवारम् एकवारं ककार एकवारं ह्रीङ्कारः इति कृते सति नवाक्षराणि एकैकस्य चक्रस्य नवाक्षराणि
निष्पद्यन्ते। नवार्ण इति नवार्णपदम् एकवारं जी चिदगगनचन्द्रिकायाम् आगच्छति नवार्णं। जी तत्र नवार्णेन ये नवार्णमन्त्रं चामुण्डायाः नवार्णमन्त्रं मम मते नाभिप्रेतम्। किन्तु नवावरणदेवतानां श्रीचक्रस्थ नवावरणदेवतानाम् एकैकस्य चक्रस्य एकैकं वर्णं एकैकं कूटाक्षरं भवति। जी तान् आहत्य नवाक्षरी विद्या इति जी परिशिष्ट पद्धत्यादिषु वर्तते। तस्यैव नवाक्षर अत्र प्रसङ्गः वर्तते। नवसङ्ख्याकस्वरूपभेदाः नवमूर्तिः नवसङ्ख्याकरूपभेदाः पठ्यतां। जडत्वात् प्रमेयरूपं कुत्र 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 जातं जडत्वात् रूपं रामसलाई महाभागाः सम्प्राप्ता किम्? जी स्वामी पर आवाज में खड्विंशतमः सूत्रं जी जी हाँ जड़त्वात्। सरसराय जी पढ़ेंगे। सर आप पढ़िए, आवाज नहीं आ रही है साहब सर। जडत्वात् जड़त्वात् प्रमेय रूपं चतुर्दशारात्मकं सुषुप्तिपुरं विसर्ग प्राधान्यात् उभय प्राधान्याच्च त्रिधा खिद्यते। प्रमाण रूपं दशारद्वयात्मकं जाग्रत्पुरमपि तथा प्रमात्र रूपम् अष्टारात्मकं स्वप्नपुरमपि तथा इति नवचक्र विवेकः। एतत् चक्रं तत्तद्दशारूपेण नवधा विलासं स्यात् सा त्रिपुरेश्वर्याः बिम्बं भवति इति हृदयताभिप्रायः। कृतगताभिप्रायः स्पष्टं जी स्पष्टं भवति। मूर्तिस्ते जननी त्रिधाम घटिता स्थूलाति सूक्ष्मा परा। अत्र सूक्ष्मा मूर्तिः अपि मन्त्रात्मिका वर्तते, वर्णात्मिका अक्षरात्मिका। सूक्ष्मा मूर्तिः श्रीचक्रात्मिका, सा च मातृकात्मिका और मंत्रस्य मातृका वर्णात्मकः। मंत्रम इति पदेन आदिक्षान्त इति मंत्राणां एवं भवति। एवं शिवस्य सगुणस्वरूपं प्रकृतिमेव उत्कृष्य उपास्यत्व संभावनया नवचक्रेश्वरीं व्युत्पाद्य तस्याश्चैत्यत्वे प्रसिद्धे संभावितम् उपास्यत्व व्याहृति शंका कारणत्वं प्रवादम अपवादन्नाह चैतन्यता इत्यादि इति रजडेति संप्रत्ययः विमर्शस्य चित् साम्ये प्रतिपादयन् जडत्वम् अपवदति। चैतन्यता जड़ता जडता च विमर्शचित्योः चैतन्यता अन्यथा च जडता च विमर्शचित्यो तुल्या यदिन्द्वनलयोरुभयं तदिच्छा तुल्या यदिन्द्वनलयोरुभयं तदिच्छः आत्कर्मचावगलितं तु मिथ्यो जडत्वात् स्यात् कर्म चावगलितं तु मिथो जडत्वात् योः समपदं च दधाद्विरूपम्। ज्ञानं तयोः समपदं च तथा द्विरूपम्। अस्य अन्वय एवं भविष्यति चैतन्यता च जडचात् विमर्शचित्यो तुल्याः। विमर्शचित्योः चैतन्यता च जडता च तुल्या उभया यद्योरुभयं तदिच्छा। यद् इंदुः और अनलयोः चैतन्यता जडता भवति तदिच्छा स्यात् कर्म चावगलितं मिथो जडत्वात्। मिथो जडित्वात् तस्य क्रियायाः तस्मिन् अवगलितं विलापः विश्रांति। ज्ञानं तयोः समपदं ज्ञानेच्छा क्रिया इति त्रिश्रेणां जडत्वा विमर्श और तस्य विमर्श चित्ति इति चित्योः समन्वयेन कथं द्विरूपं जडत्वात् ज्ञानं तयोः समपदं च तथा द्विरूपं। ज्ञानेच्छा क्रिया इत्यनयोः समपदम् और द्वैरूप्यं कथं भवति इति 27तमे विशदायते।
विमर्शचित्योः विमर्शप्रकाशयोः चैतन्यतया च जडता च तुल्या। पठ्यतां रामसुलाई जी। उभयोरपि प्रत्येकं चैतन्यजडत्वं जडत्वं च भवतीति चमत्कारः। अयं चमत्कारो अन्योन्य व्याप्तिनिबन्धनः। व्यापकमेव चैतन्यं व्याप्यमेव जडमिति द्वयोरपि व्यापकत्वे व्याप्यत्वे च सति चिदचिद भावचमत्कारो निर्विशेषेण कर्तव्यः इति भावः। उभौ एते प्रकाशविमर्शौ इच्छा ज्ञान क्रियावन्तौ इति विमर्शस्य अजडत्व प्रतिपादने हेतुमः। यस्मात् कारणात् इंदु अनलयोः उभयं द्वयं तदिच्छा तयोः प्रकाश विमर्शयोरिच्छा प्रकाशस्य कदाचित् व्यापकत्वे अनल इच्छा भवति व्याप्यत्वे विमर्शस्य तथा विमर्शस्य इंद्रिच्छेवेति नाशंकनीयम्। तस्य विमर्शस्य व्यापकदशायां तदिच्छायाः इंदोरग्नै वैभव प्राप्तिरगणितमेव प्रकाशेच्छाया अग्नेरपि तद्व्याप्येदन्तायाम् इंदुजाद्य प्राप्तेरविन्दुत्वमेव। चिदचिद भाव चमत्कारः चमत्कार इति पदेन अद्भुता स्थितिः अभिप्रेता। जी जी। अन्यत्र चमत्कार विश्रान्तिः और किमस्ति चमत्कारस्य रसः चमत्कार विश्रान्तिः रसे सारश्चमत्कारः तत्रापि अद्भुतो रसः। यत् अद्भुतः चमत्कारः जी जी अत्र अद्भुतः अद्भुते अर्थे जी जी। तस्यैकस्य शिवस्य मानकगुणप्रोद्भासि एकान्तिक्युपेता अस्ति। एकान्तिक तस्य किं तदादिविशिष्ट माया किं परब्रह्मनिमाश्लेषता तत्रैश्वर्य यत्रैश्वर्यवती ईश्वरेति एकान्तिक्युपेता अस्ति। अत्रापि चमत्कारेण एकान्तिकी इति अभिप्रेतम् अस्ति। चमत्कारः अत्र आस्वादनार्थं चमु आस्वादनार्थ धातुः नास्ति। धातुः चमु चमु अदने चमुवदने जी चमुवदने अदने किंचित भज्यते स्वरतः पर आयाति। हाँ किंचित चमत्कार अग्निरविं प्रकाश विमर्शयोर्विमर्शे व्यवहार पदे स्वरूपस्य अनलेन्दु अनलेन्दु इंदुद्वयस्य इंदुद्वयस्य अन्योन्यमेषितव्येच्छारूपेण प्रत्येकं जडाजडत्वमुक्त्वा मिथः कर्तिकार्यरूपं जडाजडत्वमः। मिथः अविगलितं व्याप्तं कर्ता खलु कर्म व्याप्यते। अतः परस्परम अविगलितं व्यसितं कर्म च भवति। भूतात् कर्ता च भवति। भूतात् कर्ता च भूतात् का अभिप्राय शंकर? भूतात् कर्ता च भवति। भूतात् अतः परस्परम अविगलितं ग्रसितं कर्म च भवति और ये कर्म च भवति कर्ता च भवति। मिथः अवगलितं व्याप्य कर्ता खलु कर्म कर्ता कर्म इति व्यवहारः व्यवहारात् अतीतम्
कार्यकारण कर्तृकार्य रूपम जड़ा जड़त्वं यत् जड़ा जड़त्व चमत्कारः प्रोक्तः तस्यैव अत्र विस्तारः वर्तते। तत्र परस्परम् अविगलितं ग्रसितं कर्म भवति, कर्मापि भवति, भूता स्पष्टं जडत्वात् कर्म भवति, अजडत्वात् कर्ता भवति, जडत्वात् उभयोः अविनाभावात् कर्तृकर्मणोः जडत्व चमत्कारवशात् तत्रैव कर्तृत्वं कर्मत्वम् अपि भवति। तयोः समं पदम् अन्योन्य विषयत्वात् तुल्यरूपं ज्ञानं च तथा पूर्वद्रूपम् अन्योन्यं ज्ञाता च भवति ज्ञानं च भवति इत्यर्थः। एवं इंदु अनलयोर्विमर्श प्रकाशयोः ईशितव्येच्छा भावे कारकर्तृत्व भावे ज्ञाति भावे मिथो निर्विशेषे सति प्रकाश तत्त्वं जड़मिति दुराग्रहे विवेकहीनताम् आपादयति इत्यर्थः। मतान्तरे केषाञ्चित् मते प्रकाशस्य अत्र तेषां मते प्रकाशतत्त्वं जडम् इति, अत्र प्रकाशः सुप्रकाशात्मकत्वात् चैतन्यम् अपि चैतन्यम् एव प्रकाशस्य जडम् इति दुराग्रहे विवेकहीनताम् आपादयति। प्रकाशतत्त्वं जडम् इति येषां दुराग्रहः तेषां विवेकहीनता, अर्थात् ते जडाजडयोः प्रकाशविमर्शयोः अन्योन्य प्रकाशविमर्शयोः अविनाभावविषये प्रबुद्धाः सन्ति। तेषां विवेकः पृथक् विवेक्तुं तेषां सामर्थ्याभावः। पक्षद्वये वृत्तिवशात्रयाणां सत्त्वेऽपि परिवृत्तिवशात्रयाणाम् चादिकर्तृतया प्रतिधामधाम्नाम् इच्छादिकर्तृतयता प्रतिधामधाम्नाम् पत्रवृत्ति षट्सत्रवृत्तिषु षट्स्वत्रवृत्तिषु च कारणकार्यता स्यात् बिन्वक्षयोर्मभवयोः पफवर्णयोश्च क्षयोर्मभवो पापवर्गयोश्च अधखण्डत्रयात्मनो मातृकामहामन्त्रस्य प्रतिबन्धम् उभयपक्षात् न सदा वर्तनं भवेत्। खण्डानाम् अन्योन्यमादिमध्यान्त तत्त्वनिर्विशेषे अन्योन्य कार्यकारणभावचमत्कारश्चक्राकारता च भवति इति एतद् रहस्यम् एतद् व्युत्पादयति। इदानीं सर्वादौ मन्त्राणां विग्रहात्मकं देव्या विग्रहं प्रोक्त्वा तदनन्तरं वर्णानां तत्र बाहूनां समन्वयः कृतं दशासु, तदनन्तरं एतेषां 15 नित्यानां सह समन्वयः जातः, 15 नित्यानां चक्रवर्तेः नवावरणदेवता देवतात्मकत्वं प्रतिपादितम्। इदानीं जडाजडयोः चमत्कारः यत् स्यात् तत् प्रोक्तम्। इदानीं त्रिखण्डत्रयात्मनो मातृका महामन्त्रस्य खण्डत्रयात्मकं अग्नि सूर्य और चंद्र यद्वा मतांतरे भवति प्रमाण प्रमेय मात्र प्रमाण प्रमेय इति खण्डे मातृकासु मातृका महामन्त्रस्य अत्र विवरणं भवति। मातृका प्रतिबन्धम् उभयपक्षात् तथा वर्तनं भवेत्। अन्योन्यमादिमध्यान्त तत्त्वनिर्विशेषे खण्डानाम् अन्योन्यमादिमध्यान्त तत्त्वनिर्विशेषे खण्डानां यद् अन्तिमः खण्डः सोमात्मकः भवति, अग्न्यात्मकः, पश्चात् पुनः सूर्यात्मकः, तदनन्तरं भवति
यत्र यदि बाला इति अस्य चिन्तनं क्रियते तर्हि सुकरं सुबोधकं अन्योन्यम् अतिमध्यन्ततत्त्वविशेषे अन्योन्य कार्यकारणभाव चमत्कारश्चक्र चक्राकारता च भवति इति रहस्यं व्युत्पादयति। त्रयाणां धाम्नां पदानां सूत्रस्य अर्थः पक्षद्वये परिवृत्ति। अच्छा, ये मम तु स्वयं इदानीं स्वयं पठ्यतां पक्षद्वये परिवृत्ति जी पक्षद्वय इत्यादि त्रयाणां धाम्नां पदानां मन्दखण्डानाम् इत्यर्थः। पक्षद्वयेपि दक्षिणतो वामतश्च इत्यर्थः। परिवृत्तिवशात् आवर्तवशात् प्रतिधाम प्रतिपदम् इच्छादिकत्रितयता इच्छात्वं ज्ञानत्वं क्रियात्वं च भवति। यस्य कस्यचिद्वा खण्डस्य आदित्वाङ्गीकारे इच्छात्वं, मध्यत्वाङ्गीकारे ज्ञानत्वम्, अन्तत्वाङ्गीकारे क्रियात्वमिति विवेकः। खण्डत्रयम् इत्यस्य ज्ञानेच्छा क्रिया इति एव अर्थः। जी जी अंगीकारे खण्डत्रये उक्तमर्यादया षट्सु वृत्तिषु सर्वासु बिन्दुक्षयोः स्वरवर्गस्तस्य बिन्दोः चकारस्य च तथा म भवयोः व्यापक वर्ग सन्निवेशवतो मकारस्य स्पर्श वर्गस्य तयोर्मकार वकारयोः युगलस्य स्पर्श वर्गस्य तयोरेव पकार पकारयोः युगलस्य स्वर्ग वर्गस्य तस्य विसर्गस्य चान्योन्यं कार्यकारण भाव भवति। अयमर्थः प्रतिखंडम हृदय प्रदेशात् प्राणपदात् आवर्तोदयः संभाव्यो प्रतिखंडम च हृदय प्रदेशे बिंदु विसर्गौ स्वर्गवर्गोदरे अन्तः इति बिंदु विसर्गौ स्वर्गवर्गोदरे चतुरस्य चत्र सन्निविष्टाः प्रत्यहंकार बुद्धिमनः प्रतिपादकाः पकार थकार वकार भकाराः तत्व विसर्गस्थानीयौ सकार पकार फकारौ बिंदुस्थानीयौ बकार भकारौ व्यापक वर्गोदरे मकारक्षकारौ विसर्ग बिंदुस्थानीयो विसर्गः बिंदुस्थाने एवं सति यदा सर्वेषु बिन्दुमुपक्रम्य प्रतिलोमावर्तेन व्यापक वर्गावगाहे छकार पर्यन्तम् आवर्तः तदानीं बिंदुः कारणं छकारः कार्यं छकारमारभ्य अनुलोमावर्तनेन अनुलोमावर्तेन बिंदुपर्यवसाने छकारः कारणं बिंदुः कार्यम् अथ सोदरगतं विसर्गमारभ्य स्पर्शोदरगत प फ वर्णरूपो विसर्गान्तमनुलोमेन आवर्ते विसर्गः कारणं पफरूप विसर्गः कार्यम् पफरूप विसर्गमुपक्रम्य स्वर्ग विसर्गान्त प्रतिलोमेन आवर्ते पफ विसर्गः कारणं स्वरस्थ विसर्गः कार्यम् अथ स्पर्शोदरगतं प भ वर्णरूपं बिन्दुमुपक्रम्यानुलोमेन व्यापक वर्गोदरस्थ मकार रूप बिंदु पर्यन्तमावर्ते बभरूपः बिंदुः कारणं मकार बिंदुः कार्यम् मकार बिंदुमारभ्य प्रतिलोमेन बभरूप बिंदु पर्यन्तमावर्ते मकार बिंदुः कारणं बभरूप बिंदुः कार्यमित्यद्विवेकः अत्र बिंदुक्षकारयोर्बिंदुत्वं शुद्ध विसर्ग पफवर्णयुगलस्य विसर्गत्वं शुद्धं बभवर्णयुग्ममकारयोः साङ्कर्येण बिंदुत्वं विसर्गत्वं चेति सांप्रदायिकोपदेशः प्रमेय प्रमाण प्रमात्र खंडेषु यस्य कश्चिद् वा मूलत्वाभ्युपगम सिद्धान्तः सिद्धैरेव अनुभवानुरोधेनापि कृतः अनुभवश्चैवं हि
घटादिस्फुरणे चक्षुजादिप्रमाणस्फुरणं चक्षुष्मत्प्रमातृस्फुरणं च विद्याप्य क्रमम् अनुभूयते। तत्र कश्चित् घटस्फुरणं प्रधानतया मन्यते, कश्चित् इन्द्रियस्फुरणं प्रधानं, कश्चित् प्रमातृस्फुरणम् इति तत्पुरुष प्रतिभा व्यवस्थापिते सिद्धांत तंत्रे विप्रच्छेद विषये सति सिद्ध सिद्धांतः प्रकाश विवर्ष चमत्कार भूतेषु घटा स्फुरणेषु सिद्धांते समाविष्टिरेव संतिष्ठति। सिद्धांत त्रय समष्टिरेव संतिष्ठति। ये सिद्धांत त्रयः इति पुनरवलोकनीयम्। सिद्धांत त्रयः इति किमिति स्वयंपर घटस्फुरणं प्रधानतया मन्यते एकः, स्फुरणं घटस्फुरणं विषयस्फुरणं प्रधानं, कश्चित् प्रमात्रस्फुरणम् इति। एवं सिद्धान्तत्रयाः तत्पुरुष प्रतिभा व्यवस्थापिते इन्द्रियस्फुरणं घटस्फुरणं नाम घटस्फुरणं बाह्य घटपटादीनाम् एव स्फुरणं प्रधानम्, इन्द्रियाणां स्फुरणम् एव प्रधानं, कश्चित् प्रमात्रस्फुरणम् एव प्रधानम्। ये बौद्धेषु एवं हुआ भवति। जी बौद्धानां जी सौतान्त्रिकानां मते सूत्रांतिकानां मते स्फुरणम् एव प्रधानं। सौतान्त्रिकाः घटादीनां प्रत्यक्षत्वं न बलवन्ति, किन्तु परमाणु संघात एव जी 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 स्फुरति इति सौत्रान्तिकाः। इन्द्रियाणां स्फुरणं प्रधानं द्वितीय सिद्धान्ते तो इति मे भवन्ति योगाचार माध्यमकाः। प्रमात्रस्फुरणम् इति ये भवन्ति क्षणिकविज्ञानवादिनः। सर्वत्र प्रमितिप्रमाणव्यवहारयोः आश्रयः प्रमाता भवति। बौद्धधर्मेषु प्रमितिप्रमाणव्यवहारयोः आश्रयः प्रमाता। अतएव सिद्धान्तत्रय समष्टिरेव संतिष्ठति। घटादिस्फुरणेषु अपि प्रकाश विमर्श चमत्कार भूतेषु घटादिस्फुरणेषु सिद्धान्तत्रय समष्टिरेव संतिष्ठति इति सिद्धान्तत्रयेण घटस्फुरणतावादी, इन्द्रियास्फुरणतावादी, प्रमातृस्फुरणतावादी तेषां त्रिस्त्रीणां समष्टिः एव अत्र कृतमस्ति। ननु पूर्वोक्त खंडस्वरूपस्य चतुर्दशार्विन्यासवतः सुषुप्त्यात्मनः तस्य स्वरखण्ड प्राधान्येन यजद्भिः शाक्तैः सिद्धान्तितम्। अत्र पुरा एकवारं तृतीये वा खण्डे सर्वत्र गुरुक्रमानुसारेण चतुर्दशारस्य एव सर्वादौ वर्जनीयत्वम् इति प्रतिपादितम् आसीत् पुरा। शाक्तैः एव सिद्धान्तीकृतं सिद्धान्तं चिन्निमगनिकैत्यस्वरूप अष्टारविन्यासनात्मनः शैवस्य व्याखण्डस्य प्राधान्येन यजनं शैवैः सिद्धान्तम्। अच्छा, ये सिद्धान्तत्रय समष्टिः अत्र एतेषाम् अग्रे अत्र वर्णनम् अग्रे आसीत्। पूर्वोक्त त्रिखंड रूपस्य शाक्तस्वरखण्डस्य प्राधान्येन शाक्तैः शाक्तानां सिद्धान्तः, व्यापकखण्डस्य प्राधान्येन शैवाः शैवानां सिद्धान्तः, तत्र गर्भित दशारविन्यासवत् स्पर्श पशुधर्मः प्राधान्येन जनस्य उपेक्षा विषये तस्यैव खण्डस्य प्रधान यजन औचित्य सांप्रदायिकम् इति सूत्रचतुष्टयेन प्रतिपादयति। इदानीं त्रिविधे प्राप्ते तो प्रधानं यजनं कथं करणीयम् इत्यादि यजनम् अविवेकिजनस्य उपेक्षा विषये वा स्यात्। तत्र मतान्तराणि शाक्तानां शैवानां
यत् सिद्धान्तः तं व्यावृत्य इदानीं प्रधानजन औचित्य यजन औचित्य साम्प्रदायिकं यत् भवति यजनं यनक्रमः तम् अग्रे चतुर्भिः सूत्रभिः व्युत्पादयति। चन्द्राग्निविश्रमणयोः विश्रमणयोः स्वरयादिधाम्नो चन्द्राग्निविश्रमणयोः स्वरयादिधाम्नो विश्वस्य बीजदशयोः प्रथमे पदे चित् विश्वस्य बीजदशयोः प्रथमे पदे चित् चित्ये निमज्जति परत्र चितौ चैत्यम् चित्ते निमज्जति परत्र चितौ तु चैत्यम् एतत् समस्तमुभयोल्लसिते तु भानौ एतत् समस्तमुभयोल्लसिते तु भानौ चन्द्राग्निविश्रमणयोः स्वरयादिधाम्नः चन्द्र अग्नि इत्येतेषां यत्र विश्रामः भवति तत्र यादिधाम्नः यकारादिधाम्नः विश्वस्य बीजदशयोः प्रथमे पदे चित् भवति। चित्ये निमज्जति परत्र चितौ तु चैत्यं। चित्ये इति चिति इति चिति सप्तमी चिति इत्यस्य सप्तमी चित्ये समीचीनं चितौ संपदा चित्यां चितौ चितौ निमज्जति परत्र चितौ चित्ये। अच्छा पदे चित् चित्ये निमज्जति परत्र चितौ चैत्यम् एतत् समस्त उभयोः लसिते तु भानु भानुचक्रे भानुखण्डे एतत् उभयोः उल्लासः भवति। यत् चैत्यं चितौ निमज्जति चिति चैत्यं निमज्जति उभयोः उल्लासः निमज्जनं भानौ सूर्ये भवति। इन्दौ च चोदरसीम्नि यत् स्यात् चक्रद्वयं चिदचित् ह्यवमर्दरूपं चिदचित् अभ्यवमर्दरूपं चैतन्यात्मकं चिति और अचित उभयोः अवमर्दः अन्योन्य संश्लेषात्मकः तद्भवति चक्रद्वयम् और इंदुचक्र बिंबद्वयी युगलमे तदशीति भानो बिंबस्थले चतुर्थतया समत्तम्। बिंबद्वयी युगलमेतद् युगलं बिंबद्वयम् अशीति भानो अशीति ग्रहः अत्र संख्या वा भानुः अशीत चंडांशो अशीतः सूर्यः भानौ बिंबस्थले चतुरस्रतया समस्तं चतुरस्रे बिंबस्थले एष समस्तं भवति। एकस्मिन् केवलं चित्तचैत्ययोः निमज्जनम् उभयोः समस्तम् उल्लासः भानुः भवति भानुखण्डे भवति। इन्दौ च हव्यभुवि चोदरसीम्नि यस्यात् चक्रद्वयम् सूर्ये चक्र इन्दौ भवति हव्यभुवि तस्य उदरस्य चक्रद्वयम् अर्थात् तस्य अग्नेः अग्निचक्रं सूर्यचक्रं च तत् उभयं भवति चित् अभ्यवमर्दरूपं भवति। बिंबद्वयी युगलमेतदशीति भानु एतद् उभयोः यत् युगलम् एतदशीति भानु बिंबस्थले हि चतुरस्रतया समस्तम् एतत् भानुः अशीति भानोः विशेषणं प्रति बिंबे चतुरस्रतया समस्तम् चतुरस्रे सर्वेषां अर्थात् चित् चैत्य और ये किम इंदु अग्नि इत्येतेषां चिदचिद अवमर्द रूपं यद् भवति
तत्समेषाम् आहत्य बिम्बस्थले चतुरस्रबिम्बे इति स्थितिर्भवति। तश्चतुरस्रं यष्टव्यम् इति भावः। वृत्तिः समयः वर्तते, कस्यचित् काचित् त्वरा स्यात्। राम जुलाई जी संपदा जी संपदा चंद्राग्नि भवता वृत्तिः अग्रिम श्लोक चतुष्टयोः जी चंद्राग्नियोः स्वचारिधाम्नोः स्ववर्ग व्यापक बलात्मनोः प्रयोः छन्दस्समरसस्य विश्राम विश्रांति स्थानत्वं स्वर्ग पदे अग्नेर्गन्धोः विश्राम पदे स्वर्गे चिन्रणेन चैत्यैकत्वे ऐकच्छत्रः व्यापक वर्गे चैतन्येन स्पष्टं सतीश जी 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 चंद्राग्नि चंद्राग्नि इत्यादि चंद्राग्नि विमिश्रणयोः स्वरयादिधाम्नोः स्वरवर्ग व्यापक वर्गात्मनोः पदयोः चंद्रस्य विसर्गस्य विश्रमणं विश्रांतिस्थानत्वं स्वरवर्गपदे अग्नेर्बिन्दोः विश्रमणं व्यापकवर्गपदे स्वरवर्गे चिन्निगरणेन चैत्यैकच्छत्रतः व्यापकवर्गे चैत्यनिगरणेन चिदेकः चित्रता इति भावः। चिदेकश्चित्रता इति भावः। विश्वस्य बीजदशयोः चैत्यविश्रम चिद्विश्रमयोः प्रत्येकं विश्वबीजत्वं विश्वस्य विमर्शमयत्वेन प्रकाशमयत्वेन च अनुभवामि। प्रथमे पदे स्वरपदे चित् चित्ते निमज्जति चितः दर्शनं नास्ति इत्यर्थः। परत्र व्यापकपदे तु चैत्यं चिता निमज्जति चैतस्य दर्शनं नास्ति इत्यर्थः। उभयोः लसिते उभय उल्लसिते चिच्चैतयोः उल्लसिते उल्लासरूपे भानौ तु स्पर्शखण्डे तु एवं चिच्चैत्ययुगलं समस्तम् अन्योन्यनिगरणस्वरूपं चिच्चैत्यरूपम् अभयमपि तत्त्वं सम्भूय दर्शनपदे भवति। शिवशक्त्योः उभयोरपि दर्शनस्थानत्वात् भानुरूपं जागृच्चक्रमेव प्राधान्येन यजनीयम् इति विवेकः। इति विवेकः। अत्र दर्शन भानु जागृच्चक्रमेव प्राधान्येन यजनीयम् इति विवेकः। चतुर्दशारे गर्भित चित्स्वरूपं यत् चैत्यम् अष्टात् गर्भित चैत्य स्वरूपा या चित् एवमेतत् चक्रद्वयाधिष्ठात्रिभूतं देवता युगलं दशारद्वयाधिष्ठात्रिभूते चतुरस्र संकेत सम्मिलितम् अत एवास्य चक्रस्य चतुरस्र भाव उत्पादयति। अग्रे जागृत चक्रम एव प्राधान्यतया इति कथं प्रोक्तं चतुरस्रं प्राधान्येन यष्टव्यम् इति निष्कर्षः। यतो हि अन्यथापि चतुरस्रं सम्पूर्णं चक्रं व्याप्नोति। सिद्धयः नवसु चक्रेषु सिद्धयः अपि भवन्ति। एकस्मिन् कश्चित् सम्प्रदायभेदेन चक्रेषु इमा ब्रह्मादि देवता अपि भवन्ति प्रतिचक्रे और मुद्रास्तु भवन्ति। अतएव अत्र मातृका चक्र दृशापि प्राधान्यं चतुर्थ एव प्राधान्यतया सम्पूर्णं चक्रं मोहनीयं सम्पूर्णं चक्रं प्राधान्य अस्य अग्रे पठ्यतां श्लोकः चतुर्दशारे
इन्दौ चाव्यभुजि चोदरसीं नियत्स्यात् चक्रद्वयं चिदचिद् दौ चिदचिद् दौ च हव्यभुजिचोदरसीं नियत्स्यात् इन्दौ चाव्यभुजि चोदरसीं हव्यभुजिचोदरसिं नियत्स्यात् नियत्स्यात् स्यात् चक्रचिदचित् चक्रद्वयं चक्रद्वयं चिदचिदभ्यवमर्दरूपम् रूपम् इन्दौ च हव्यभुजिचोदरसीं नियत्स्यात् चक्रद्वयं चिदचिदवमर्दरूपम् किं शुद्धिपत्रम् अवलोक्यते जी संप्रदा अनन्तरं पश्यामः बिम्बद्वयी बिम्बद्वयी इतः चक्रराजामिनीतम् इति चतुःपञ्चश्लोकं सूत्राणि अवशिष्टानि सन्ति। श्वः पुरी जी सर जी भवनं जी श्वः स्वामिपद तत्र आगम्यते सायं सायमत्र आगम्यतां रामसराय जी परश्वः कल अष्टमी है। जी जी कल अष्टमी है। हाँ तो परसों है नहीं अष्टमी, कल ही है। हाँ तो कल परसों तो नवमी चलित होता है। अष्टवा चलित 4 बजे निकले, ठीक है ठीक 4 बजे में क्लास 4 बजे कोई मेरी क्लास कोई नहीं करेंगे कल कोई बात नहीं। 4 बजे मेरी क्लास क्या जी? नहीं करेंगे कल बैठ छुट्टी करेंगे कोई बात नहीं। सब चलेंगे, क्लास को मैं बैक कर दूंगा कोई बात नहीं। कल क्लास नहीं लेंगे कोई बात नहीं सर, ठीक है चलेंगे। तो अपराह्ने आगम्यतां यतो हि बहुविलम्बः न स्यात् उत्तमम् इति आवर्तने। ये अस्तु।